दधिस्नानं समर्पयामि। दधिस्नानन्द शुद्धोदकेन स्नानं षडः। घृतस्नान। ॐ नवानि दोषमुदपन्नं सर्वं सन्तोषकारकं घृतं तुभ्यं प्रदास्यामि स्नानार्थं शिवाय नीलकण्ठेश्वर महारुद्राय दिव्य घृतस्नानं समर्पयामि। घृतस्नानन्द शुद्धोदकेन स्नानं षडः। मधुस्नान। ॐ दिव्यै पुष्पै समुद्भूतं सर्वगुणसमन्वितं मधुरं मधुना माढ्यं स्नानार्थं प्रतिगृह्यताम्। ॐ नमः शिवाय नीलकण्ठेश्वर महारुद्राय दिव्य मधुस्नानं समर्पयामि। मधुस्नानन्दे शुद्धोदकेन स्नानं षडः। ततः शर्करा स्नान। ॐ मृत्युनाशा समुद्भूता शर्करा पुष्टिकारिका फलापहारिका दिव्य स्नानार्थं प्रतिगृह्यताम्। ॐ नमः शिवाय नीलकण्ठेश्वर महारुद्राय दिव्य शर्करा स्नानं समर्पयामि। शर्करा स्नानन्दे शुद्धोदकेन स्नानं षडः। ततः पञ्चामृत स्नान। ॐ पञ्चामृतं मया नीतं पयोदधि मधु सर्वरजो समायुक्तं स्नानार्थं ॐ नमः शिवाय नीलकण्ठेश्वर महारुद्राय पञ्चामृत स्नानं षडः। पञ्चामृत स्नानार्थे पुनः शुद्धोदकेन स्नानं षडः। ततः शुद्धोदक स्नान। ॐ गङ्गा गोदावरी देवा पयोऽसि यमुना तथा सरस्वती तीर्थगतं स्नानार्थं ॐ नमः शिवाय नीलकण्ठेश्वर महारुद्राय शुद्धोदकेन स्नानं षडः। पुनः शुद्धोदकेन स्नान्यो बहुषडाः। ततः गन्धोदकस्नान। ॐ मलयाचलसम्भूतं चन्दनं गुरुसन्निभां चन्दनं देवदेवेश स्नानार्थं प्रतिगृह्यताम्। शिवाय नीलकण्ठेश्वर महारुद्राय स्नानं समर्पयामि। स्नानार्थे पुनः ततः उद्वर्तन स्नान। ॐ नानासुगन्धद्रव्यं च चन्दनं रोचमेदूतम् उद्वर्तनं मया गतं स्नानार्थं प्रतिगृह्यताम्। शिवाय नीलकण्ठेश्वर महारुद्राय उद्वर्तन स्नानं समर्पयामि। पुनः शुद्धोदकेन स्नानं षडः। ततः विजयस्नान। भाङ्ग अस्ति। ॐ शिवाकृतिकरं रम्यं दिव्यभावसमान्वितं विजयस्नानार्थं भक्त्या ॐ नमः शिवाय नीलकण्ठेश्वर महारुद्राय विजया स्नानं समर्पयामि। स्नानार्थे शुद्धोदकेन स्नानं षडः। शुद्धजलस्नान। ॐ वैष्णामैर्भोगस्थानरुचैर्धातन महेरणायजोषोपसेवतमोरसो तस्य वार्यो देहमौषधेर्वमातरसमातरममामि मौषस्य संज्ञाय यथा जनाः। ततः नवनीतो घर्षणः। महालक्ष्मी सागर महादेवाय नमो नमः। ॐ सद्यो जातं प्रपद्यामि सद्यो जाताय वे नमो नमः। भवे भवनाथ भवे भवत्समां भवद भवाय नमः। ॐ नमो वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बणाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मननमनाय नमः। ॐ अघोरेभ्यो तघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यो सर्वेभ्यः सर्वसर्वेभ्यो नमस्तेऽस्तु रुद्रारूपेभ्यः। ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ॐ ईशान सर्वविद्यानं ईश्वर सर्वभूतानं ब्रह्मणोऽधिपति ब्रह्माधिपतेः सदाशिवो मस्तु सदा शिवोऽहम्। ॐ नगेन्द्रहाराय त्रिलोचनाय तस्मा। शङ्करङ्गाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय तस्मै नकाराय नमः शिवाय तस्मै नकाराय नमः शिवाय शिवाय गौरे वदनाय वृन्दा सूर्याय दाक्षाय शरणासकाय श्रीनीलकण्ठाय वृषध्वजाय तस्मै शिखाराय नमः शिवाय तस्मै शिखाराय नमः शिवाय तस्मै शिखाराय नमः शिवाय वासेशकुम्भो भवगौतमाय मुनीन्द्रदेवा सिद्धशेखराय चन्द्राकवैश्वानरलोचनाय तस्मै वकाराय नमः शिवाय तस्मै वकाराय नमः शिवाय तस्मै वकाराय नमः शिवाय स्वरूपाय जटाधराय सेनाकहस्ताय सनातनाय देव्याय देवाय दिगम्बराय तस्मै यकाराय नमः शिवाय तस्मै यकाराय नमः शिवाय तस्मै यकाराय नमः शिवाय पञ्चाक्षरं वेदं पुण्य या पटे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। अकर्म कर्मदायक सम्भ सदा शिव नीलकण्ठेश्वर महादेवं आश्रीमातरे कर्ता कर्ते सपरिवार वर्गंकर मंगल विधान सकल मनस्कामना पूर्ण सर्वे बोलानंद कवा हरि बोल। ओम अस्य श्री शतरुद्र इत्याध्यायस्य सदा शिव नीलकण्ठेश्वर महादेव देवता मदजमानस्य पुत्र कौंडिन्यपुत्रेण समुद्रमन्ना काम मुख्य चतुर्वर्ग फलरथ କଣ କହିଥିଲେ କୋଉ ଦଶା ଖଣ୍ଡନ ପାଇଁ? ଶୁକ୍ର ମହାଦଶାରେ ଶନି ଅନ୍ତର୍ଦଶା। ଶୁକ୍ର ମହାଦଶାୟାଂ ଭେଦ ଶନି ଅନ୍ତର୍ଦଶାୟାଂ ସର୍କଳ ବ୍ରାହ୍ମ କର୍ମଦାୟକ ସମ୍ଭ ସଦାଶିବ ନୀଳକଣ୍ଠେଶ୍ୱର ମହାଦେବ ଶ୍ରୀ ଲିଙ୍ଗମସ୍ତକ ପରି ଶତ୍ରୁ ରୁଦ୍ରାଭିଷେକ କର୍ମଣେ ବିନିଯୋଗ। ओम मनोरजतरजो सदा मज्जस्य बृहस्पतिर्यज्ञमिमं तनोतु अरिष्टं यज्ञं सम्यं दधातु विश्वदेवाशयमाद्यं ताम प्रतिष्ठं पुष्टाभ्यां नमः। अबोधग्नि समिदं प्रतिधेनुं विवायते मुषासं जहवाैर्च वा प्रभयामुजिहानः प्रभावो वस्त्रे सतेना कमच्छ तर्जनेभ्यां स्वाहा। ॐ मरुदानं देवरते पृथिव्यां वैश्वानरमृतमजातमग्निं कवें सम्राजमतिथिं जनानामाशानपत्रं जनं तदेवा मध्यमाभ्यं शेखाय वर्माणि ते वर्मणा छादयामि समस्तराजामृतनानवस्तात् उरुर्वनीयो वरुणस्ते गृह्णन्तु जयं दन्त्वानुदेवामदन्तु अनामिकाभ्यां कवचाभ्यां ॐ प्रमुञ्च धन्वनस्तमुभयरत्नभ्यां यश्च ते हस्तैशवपराता भगवो कनिष्ठिकाभ्यां कौशलाः ॐ मानस्तकेतने मानव उष्मान घोषमान स्वे शरीर सह मानव रुद्रभामिन पतिर अभिसंदन सतमत्वा हवामहे करतल करकृष्णाभ्यस्त्राय पट ध्यान। ॐ त्रिनेत्रं चतुर्भुजं सौम्यं सन्दं सर्वाभरणभूषितोऽहं नीलग्रीवं शशाङ्कचिह्नं शुद्धस्फटिकसङ्काशं नागजज्ञोपवेदनोऽहं व्याघ्रचर्मोदरीयकं कमण्डलक्ष्यसूत्रास्तं अभयवरदस्तं त्रिशूलस्तं त्रिलोकबिलजटा जगामुद्यत्प्लाटिनामृतेन परिप्लुतं दिव्यभोगसमाकुलं दिग्देवता समावृतं सुरासुरे नमस्कृतं वृषभस्कं न समारूढं उमाद्यहृतधारिणं नित्यं शाश्वतं शुद्धं ध्रुवमक्षयमव्ययमव्यगतं। विश्वरूपिण अहं श्री सम्म सदाशिव नीलकण्ठेश्वर महादेवाय चरणारविन्दजुगले ध्याये ध्यानपुष्पं समर्पयामि। समर्पयामि।